श्रीमद्भागवत महापुराणं चतुर्थस्कन्धः अथ विंशोऽध्यायः நான்காவது ஸ்கந்தம் 20வது அத்தியாயம். பிருத்துவின் வேள்விச்சாலையில் பகவான் விஷ்ணு காட்சியளித்தல். இந்த அத்தியாயத்தில் பிருத்து ஸ்துதி 23வது ஸ்லோகத்திலிருந்து 31வது வரை பாடப்படுகிறது. மைத்ரேய உவாச்ச भगवानपि वैकुण्ठः साकं मघवता विभुः यज्ञैर्यज्ञपतिस्तुष्टो यज्ञभुक्तमभाषत. श्रीभगवानुवाच एष ताकार्षिद्भङ्गं हयमेधशतस्यः क्षमापयत आत्मानम् अमुष्य क्षन्तुमर्हसि. सुधीयः साधवो लोके नरदेव नरोत्तमाः नाभिद्गृह्यन्ति भूतेभ्यो यर्हिनात्मा कलेवरम्. पुरुषा यदि मुह्यन्ति त्वादृशा देवमायया श्रम एव परं जातो दीर्घया वृद्धसेवया. अतः कायमिमं विद्वान् अविद्याकामकर्मभिः आरब्ध इति नैवास्मिन् प्रतिबुद्धोऽनुषज्यते. असंसक्तः शरीरेऽस्मिन् अमुनोत्पादिते गृहे अपत्ये द्रविणे वापि कः कुर्यात् ममतां बुधः. एकशुद्धः स्वयं ज्योतिर्निर्गुणोऽसौ गुणाश्रयः सर्वगो नावृतः साक्षी निरात्मात्मात्मनः परः. य एवं सन्तमात्मानम् आत्मस्थं वेद पूरुषः नाज्यते प्रकृतिस्थोऽपि तद्गुणैः समयि स्थितः. यस्वधर्मेण मां नित्यं निराशी श्रद्धयान्वितः भजते शनकैस्तस्य मनोराजन् प्रसीदति. परित्यक्तगुणः सम्यक् दर्शनो विशदाशयः शान्तिं मे समवस्थानं ब्रह्मकैवल्यमश्नुते. उदासीनम् इवाध्यक्षं द्रव्यज्ञानक्रियात्मनां कूटस्थम् इममात्मानं यो वेदाप्नोति शोभनम्. भिन्नस्य लिङ्गस्य गुणप्रवाहो द्रव्यक्रियाकारकचेतनात्मनः दृष्टासु सम्पत्सु विपत्सु सूरयो न विक्रियन्ते मयि बद्धसौहृदाः. समः समानोत्तममध्यमाधमः सुखे च दुःखे च जितेन्द्रियाशयः मयोपक्लुप्ताखिललोकसंयुतो विदत्स्व वीराखिललोकरक्षणम्. श्रेयः प्रजापालनमेव राज्ञो यत्साम्पराये सुकृतात् षष्ठमंशं हर्तान् यथाहृदपुण्यः प्रजानाम् अरक्षिता करहारोगमत्ति. एवं द्विजाग्र्यानुमतानुवृत्तधर्मप्रधानोऽन्यतमो पिता स्याः ह्रस्वेन कालेन गृहोपयातान् द्रष्टासि सिद्धान् अनुरक्तलोकः. वरं च मत्कञ्चन मानवेन्द्र वृणीष्वदेहं गुणशीलयन्त्रितः नाहं मखैर्वै सुलभस्तपोभिर्योगेन वा यत्समचित्तवर्ती. मैत्रेय उवाच स इत्थं लोकगुरुणा विश्वक्सेनेन विश्वजित् अनुशासित आदेशं शिरसा जगृहे हरेः. स्पृशन्तं पादयोः प्रेम्णा व्रीडितं स्वेन कर्मणा शतक्रतुं परिष्वज्य विद्वेषं विससर्जः.
भगवानत विश्वात्मा पृतुनोपहृतार्हणः समुज्जिहानया भक्त्या गृहीतचरणाम्बुजः प्रस्थानाभिमुखोऽभ्येनम् अनुग्रहविलम्बितः पश्यन् पद्मफलासाक्षो न प्रतस्ते सुहृत्सतां स आदिराजो रचिताञ्जलिर्हरिं विलोकितुं नाशगतश्रुलोचनः न किञ्चनोवाच स बाष्पविक्लवो हृदोपगुह्यामुपदातवस्थितः अतावमृज्याश्रुकलाविलोकयन् अदृप्तदृग्गोचरमाह पूरुषं पदास्पृशन्तं क्षितिमं स उन्नते विन्यस्तः हस्ताग्रमुरङ्गविद्विषः ऋतुस्तुतिः ऋतुरुवाच वरान् विभो त्वद्वरदेश्वराद्भुतः कथं वृणीते गुणविक्रियात्मनां येनारकानामपि सन्ति देहिनां तानीश कैवल्यपते वृणेन च न कामयेनाथ तदप्यहं क्वचित् न यत्र युष्मच्चरणाम्बुजासवः महत्तमान्तर्हृदयान्मुगच्युतो विधत्स्वकर्णायुतमेष मे वरः स उत्तमश्लोकमहन्मुखच्युतो भवत्पदाम्बोजसुधागणानिलः स्मृतिं पुनर्विस्मृततत्त्ववर्त्मनां कुयोगिनां नो वितरत्यलं वरैः यशः शिवं शुश्रव आर्यसङ्गमे यदृच्छया चोपशृणोति ते सकृत् कथं गुणज्ञो विरमेद्विना पशुं शीर्यत्प्रवव्रे गुणसङ्ग्रहेच्छया अथा भजे त्वाखिलपुरुषोत्तमं गुणालयं पद्मकरेवलालसः अप्यावयोरेकपतिस्पृधो कलिः न स्यात् कृत्वच्चरणैर्कतानयोः जगज्जनन्यां जगदीश वैश्यसं स्यादेव यत्कर्मणि न समीहितं करोषि फल्क्वप्युरुदीनवत्सलः स्वयेव धिष्ण्येभिरतस्य किं तया भजन्त्यतत्त्वामत एव साधवो युधस्तमाया गुणविभ्रमोदयं भवत्पदानुस्मरणादृते सतां निमित्तमन्यद्भगवन्न विद्महे मन्ये गिरं ते जगतां विमोहिनीं वरं वृणीष्वेति भजन्तमात्तयत् वाचानुतन्त्या यदि ते जनोऽसितः कथं पुनः कर्म करोति मोहितः त्वन्माययाद्धा जनैष खण्डितो यदन्यदा शास्तरुतात्मनो बुधः यथाचरेद्बालहितं पिता स्वयं तथा त्वमेवार्हसि नः समीहितुं ऋतुस्तुति நிறைவடைகிறது मैत्रेय उवाच इत्यादिराजेन नुतः स विश्वदृक् तमाहराजन्मयि भक्तिरस्तु ते तिष्ठ्येदृशी धीर्मयि ते कृतायया मायां मदीयां तरति स्म दुस्त्यजां तत्त्वं कुरु मयादिष्टम् अप्रमत्तः प्रजापते मदादेशकरो लोकः सर्वत्राप्नोति शोभनम् मैत्रेय उवाच इति वैन्यस्य राजर्षेः प्रतिनन्द्यार्थवद्वचः पूजितोऽनुगृहीत्वैनं गन्तुं चक्रे च्युतो मतिं देवर्षि पितृगन्धर्वसिद्धचारणपन्नगाः किन्नराप्सरसो मर्त्याः खगाभूतान्यनेकशः यज्ञेश्वरधिया राज्ञा वाग्विद्याञ्जलिभक्तितः
सभाजिता ययुः सर्वे वैकुण्ठानुगतास्ततः भगवानपि राजर्षेः सोपाध्यायस्य चाच्युतः हरन्निव मनोमुष्य स्वधाम प्रत्यपद्यत अदृष्टाय नमस्कृत्य नृपः सन्दर्शितात्मने अव्यक्ताय च देवानां देवाय स्वपुरं ययौ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे 20ोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।